नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। प्रमुख व्यवसायिनः श्री एम्.ए. यूसफ अली महोदयस्य लुलु ग्रूप् संघस्य सार्वजनीनकेन्द्रं 25-द्विसहस्रतमे वर्षे 850-800 कोटि रूप्यकाणि लाभरूपेण सम्पादयति स्म। निक्षेपकाणां च 5,80,700 कोटि रूप्यकाणि लाभविहितरूपेण च लुलु संघः प्रख्यापयति च। अतीतवर्षस्य आयः 4.1% प्रवर्ध्य $7.9 बिलियन् रूप्यकाणाम् उपरि आयाति स्म। भक्ष्योत्पन्नानाम् इलेक्ट्रोनिक् वस्तूनां च वर्धितविक्रमाः एव आयस्रोतः इति लुलु संघः प्रस्तौति स्म। अतीतवर्षः लुलु संघः 40 नूतनसङ्ग्रहशालाः आरभत। अधुना 67-200 सङ्ग्रहशालाः प्रवर्तन्ते। ईदृशायां विपुलायां पद्धत्यां निक्षेपकाणां कृते बहवः अवसराणि सन्तीति लुलु संघस्य मेधावी श्री एम्.ए. यूसफ अली GCC राष्ट्रराजधान्यः परस्परं सम्बन्धयित्वा आविष्कृता रेल्यानपद्धतिः पुनरपि सक्रियरूपेण वर्तितुं निश्चिताय। 30-2000 वर्षे पद्धत्याः पूर्तीकरणं भविष्यतीति मुख्यकार्यदर्शी जनरल जासिम अल बुदैवी प्रास्तौत्। केषुचित् GCC राष्ट्रेषु रेल रथ्यायाः निर्माणप्रवर्तनं सजीवे एव वर्तते। इतरराष्ट्रेषु प्रारम्भघट्टे च GCC राष्ट्राणां राजधानीषु परस्परं सम्बन्धीकृत्य एव नूतनरथ्या आविर्भवति। रथ्यायाः पूर्तीकरणात् परं GCC राष्ट्राणां यात्रा वस्तुगमनागमने च महत्तराणि परिवर्तनानि भविष्यन्ति। कुवैत्, सौदी अरेबिया, बहरीन्, ഖത്തർ, ഒമാൻ, UAE പ്രഭൃതീനാം GCC അന്തർഗത षट् രാഷ്ട്രാणाം പരസ്പരം വസ്തുയാത്രാ വിഷയെ ഏകാ റെയിൽ ശൃംഖല ഏവ വിഭാവനം കരോതി। ധന്യവാദः।